वरुणाय नमः उत्तरयान् समर्पयामि वरुणाय नमः अभिवस्त्रान् समर्पयामि वरुणाय नमः प्रचेतसे नमः रक्तामृताय नमः यागस्पतये नमः वरुणाय नमः नानाविध परिमलपत्र पुष्पक्षतान् समर्पयामि वरुणाय नमः चन्दनं समर्पयामि गन्धद्वारां दरादर्शां नित्यपुष्टाङ्करीशने एं ईश्वरेगं सर्वभूतानां त्वामिहोपह्वये स्त्रियम् वरुणाय नमः चन्दनं समर्पयामि वरुणाय नमः अर्घ्यं समर्पयामि वरुणाय नमः आचमनं समर्पयामि वरुणाय नमः विशेष नानाविध परिमलपत्र पुष्पाक्षतान् समर्पयामि वरुणाय नमः प्रचेतसे नमः रक्तामृताय नमः यागस्पतये नमः वरुणाय नमः नानाविध परिमलपत्र सुवर्णाक्षतान् समर्पयामि वरुणाय नमः चन्दनं समर्पयामि वरुणाय नमः परिमल धूपमाघ्रापयामि ओम इमे धूपा सुरभिनोः दिव्यधूपा दिवासिताः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः वरुणाय नमः परिमल धूपमाघ्रापयामि वरुणाय नमः साक्षात् प्रत्यक्ष देवं दर्शयामि वरुणाय नमः कदली फलनैवेद्यं समर्पयामि वरुणाय नमः काश्मीर फलनैवेद्यं समर्पयामि वरुणाय नमः ताम्बूलं समर्पयामि वरुणाय नमः नीराजनं ओम सुधीश्वराय विद्महे पाशहस्ताय धीमहि तन्नो वरुण प्रचोदयात् वरुणाय नमः शुद्ध आचमनीयं समर्पयामि वरुणाय नमः नीराजनं दर्शयामि हेणुमणा वेंकटरमण गोविंद गोविंद वरुण देवता अनुग्रह बल प्रसाद सिद्धिरस्तु अद पुण्याहं पंचोपचारां श्रोत्रयेते अभिपूजयेते ओम अद पुण्याहं वाच्यिष्ये वाच्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितमस्तु भगवान् प्रियतां प्रजापतिः श्याम्यन्तु घोराणि श्याम्यन्तु पापानि श्याम्यन्तु पीतयः शुभानि वर्धन्तां शुभानि श्याम्यन्तु घोराणि श्याम्यन्तु पापानि श्याम्यन्तु पीतयः शुभानि वर्धन्तां शुभानि श्याम्यन्तु घोराणि श्याम्यन्तु पापानि श्याम्यन्तु पीतयः शुभानि वर्धन्तां शुभानि ओम अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तदामभिः इदं विष्णुर्विचक्रमे त्रेणानि तथेपदं समूढमस्य भागं सुरे त्रीणि पदानि चक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् विष्णुकर्माणि पश्यदैतो अमृतानि पश्यसे इन्द्रस्य जसका तद्विष्णोः परमपदकं सदा पश्यन्ति सूर्यः दिवेव चक्षुरातदं तद्विप्रासो विपण्यवो जागृवागं सस्वमिन्दते विष्णोर्यत्परं पदं द्रविणोदा स्वस्तिरस्तुरः द्रविणोदा प्रियं सदो द्रविणोदा वीरवती विष्णो द्रविणोदा रासते दीर्घमायुः सविता पश्चाता सविता पुरस्ता सविता भ्राता हिरमा पश्चिमा शोतमा शांता शांततमा शुभा शुभतमा भूता भूततमा पुण्यतमा मेच्छा मेच्छतमा मृतं मृतसाः भूता ब्रह्म पवित्रेण भूता सूर्यस्य रश्मिभिः ओम द्रविणोदा स्वस्तिरस्तनः द्रविणोदा प्रियं सदो द्रविणोदा वीरवती विष्णो द्रविणोदा रासते दीर्घमायुः सविता पश्चाता सविता पुरस्ता सविता भ्राता सविता धृतात् सविता नस्वत सर्वता आदिं सविता नो रासतं दीर्घमायुः नमो नमो भवति जायमानो नाम केतुषसामेत्यग्रे भागं देवेभ्यो विददात्याय स्वचन्द्रमा स्थिरति दीर्घमायुः विजुन्नयापदो दिविजागरं देव्याप्यागाम्यानि जनिष्ठो नर्ग्य सुजामात प्रोर्वसी दीर्घमायुः
ओम या गुंगुर्यासिनी वाणी या रागाय सरस्वती इंद्राणी महौतये वर्णानि स्वस्तये ओम पुण्याहमस्तु अस्तु आयुष्यमस्तु अस्तु अजलैश्वर्यमस्तु अस्तु यद्भावन्तद् भवन्तु वृषभज्ञोऽस्तु अस्तु ओम वृद्धिः समृद्धिः पुण्याः समृद्धिः भद्रं कर्णे विष्णुयाम देवः भद्रं पश्ये श्रेष्ठे इष्टुभिः ओम भोहिष्ठामयो भुवस्तान मोक्षे तदात्रमहीरणाय चक्षसे औषधमोरसस्तशवालेरनः औषधीरिव मातरः तस्मारङ्गमामो यस्य क्षयाय जन्मतापो जनेताजनः हरिः ओम श्रिये जातश्रिय निर्याय श्रियं वयो जरतुभ्यो ददाति श्रियं वसानमृतत्वमाय भवन्ति सत्या समितामि तद्रो हरिः ओम स्वामिने नमः वृद्धिः समृद्धिः पुण्याहं समृद्धिः ओम भोहिष्ठामयो भुवस्तान मोक्षे तदात्रमहीरणाय चक्षसे औषधमोरसस्तशवालेरनः औषधीरिव मातरः अस्मारङ्गमामो यस्य क्षयाय जन्मतापो जनेताजनः ओम हिरण्यवर्णा सुजया पावकाया सुजातकस्य भोयास्विन्द्रः अग्निव्यागर्भं वज्रे विरूपास्तानापसद्गुस्योना भवन्तु या साकं राजावर्णो याति मध्ये सच्चाकृते औपसंजनानामदुश्चतुश्रुतियो या भावकास्तानापसद्गुस्योना भवन्तु येन मादुक्षुलाभस्य तापस्य वया तन्वोपस्मृतत्वचं मे सर्वागमग्नेकं गप्सुतोर्मेव शोभतः यदलक्षं परिविरहावनतः अनानद्योना तदा सेवकं समवैकता तथाग्निन्द्रो तस्मादुदमुच्यते आपोभद्राकृतनिजापासुरग्ने सोमो विप्रतापयुक्तादिर्भयसोमदप्रचामरयोगस्थानभूज्ये ददातरमहीरणाय यक्षसेयो श्रोतमोरसस्तशवालेरनः उषधीरवमातरः तस्मारङ्गमावो यस्य क्षयाय जन्मतापो जनैताजनः दिविश्रेष्ठान्तरिक्षे पृथिव्याभृत्समब्रह्माय प्राणस्वर्जनः पवित्रेण विचर्षणीय पैदासुपुनात्मा पुनन्तु मा देवजनाः पुनन्तु मनवोऽप्रिया पुनन्तु विश्वायवः जातवेद पवित्रवतो पवित्रेण पुराणिमाग्ने ग्रत्वा ग्रतुरुन्द्रन यत्ते पवित्रमक्षसि अग्ने विततमन्त्र उभाभ्यां देवसवितः प्राजापत्यं पवित्रो शतोद्यामनं हिरणात्मा हिरण्मयो भूतं ब्रह्म विदर्पयम् इन्द्रस्य नीतिः